गजानन गणपति महाराज की जय, सिद्धनाथ महाराज की जय, महाकाल महाराज की जय, शिप्रे महारानी की जय, हरसद्धि मात की जय, शिप्रे महारानी की जय। हरिः ओम वक्रतुण्ड महाकाय सूर्यकोटि समप्रभः निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। श्रीमन्महागणाधिपते नमो नमः। अपनी आंखों पर जल लगाइएगा, नेत्रोदक स्पर्शः, अपने ऊपर जल छिड़िएगा। ओम पवित्रो पवित्रो वा सर्वांग भस्तांगतोऽपि वा यः स्मरण पुण्डरीकाक्षान् सभाभ्यन्तरा शुचिः। हाथ जोड़ के प्रणाम कीजिएगा, 3 बार आचमन कीजिएगा। ओम केशवाय नमः स्वाहा, ओम नारायणाय नमः स्वाहा, ओम माधवाय नमः स्वाहा। गोविंद इति हस्तो प्रक्षाल्यम। पुनः जल भरिएगा चम्मच के अंदर, अपनी आचमन के अंदर पुनः जल लीजिएगा। हस्ते जलमादाय हरे ओम प्रणवस्य परब्रह्म ऋषि परमात्मा देवता देवी गायत्री छंदः शरीर शुद्ध्यते प्राणायामे विनियोगः। जो अपने हाथ का जल है थाली के अंदर एक तरफ साइड में छोड़ दीजिएगा। प्राणायाम में विनियोग प्राणायाम कर लीजिएगा। अपने इष्ट देवता का ध्यान कर लीजिएगा। ओम भू ओम भुवा हम त्वः मापो ज्योतिरथो मृतम ब्रह्म भूर पुरस्रम। प्राणायाम में विनियोग, प्राणायाम में विनियोग, प्राणायाम कर लीजिएगा। ओम भू ओम भुवा हम त्वः मापो ज्योतिरथो मृतम ब्रह्म भूर पुरस्रम। अपने इष्ट देवता का ध्यान कर लीजिएगा। इष्ट देवता भ्यो नमो नमः। सब समस्त देवताओं को प्रणाम कर लीजिएगा। प्रार्थना प्रकार नमस्करोमि। ओम आपो ज्योतिरसमृतम ब्रह्म भूर्भुवः। हाथ जोड़ के प्रणाम कीजिएगा। पुनः अपने हाथ धो लीजिएगा एक बार। हस्तो प्रक्षाल्यम। हाथ जोड़िएगा। सामने मंदिर है भगवान श्री सिद्धवट महाराज का मंदिर है। सामने भगवान श्री सिद्धनाथ महाराज का मंदिर है। माता पार्वती ने पेड़ लगाया अपने हाथों से। ये भगवान श्री सिद्धवट महाराज का मंदिर है। विश्व में 4 ही पेड़ ऐसे हैं। प्रयागराज में जाएंगे तो अक्षयवट, मथावन में जाएंगे तो वंशी what, बौद्ध में जाएंगे तो बौद्ध what, और उज्जैन में अवंतिका नगरी में बाबा महाकाल के नगरी में सिद्धवट। ऐसे 4 ही what हैं। भगवान श्री सिद्धनाथ महाराज को प्रणाम कीजिएगा। विक्रम बेताल की कोई कहानी सुनी हो आपने तो विक्रम बेताल की कहानी ये सिद्ध है। राजा विक्रमादित्य ने 2000 साल तक यहाँ पे तपस्या करी और इसके नीचे ही बैठ के बेताल के ऊपर सिद्धि प्राप्त करी। वही what वृक्ष है। हाथ जोड़ के भगवान श्री सिद्धनाथ महाराज को प्रणाम कीजिएगा। सामने मंदिर में मृत्युंजय रुद्राय नीलकंठाय शंभवे अमृतेशाय सर्वाय महादेवाय ते नमः। त्र्यंबकं यजामहे सुगन्धिं पुष्पवदनं उर्वारुकमिव बन्धनः मृत्योर्मुक्षी यमामृतातः। हाथ जोड़िए भगवान श्री सिद्धवट महाराज के what वृक्ष को प्रणाम कीजिएगा। सामने मंदिर में सामने नदी में माता शिप्रा है। भगवती माता शिप्रा को प्रणाम कीजिएगा। माता भगवती शिप्रा है जो दक्षिण होकर उत्तर की ओर बह रही है। माता एकमात्र नदी विश्व की यही है। भगवान श्री सूर्य को प्रणाम कीजिएगा ऊपर आकाश में। माता शिप्रा को प्रणाम कीजिएगा। शिप्रा सरद्रपुण्यायाम ब्रह्म हत्य पहाणी अवंतिका विशेषेण शिप्रा उत्तरवाहिनी। ऊपर आकाश में प्रत्यक्ष रूप से भगवान सूर्य है, उनको प्रणाम कीजिएगा। कि जपा गनुम संकाशम काश्यपेयम महादतिम तमोरिम सरपापंगम प्रणतोस्मिम दिवाकरम। हाथ जोड़ के भगवान को प्रणाम कीजिएगा। प्रार्थना है प्रकह नमस्करोमि। पृथ्वी माता का हाथ लगाइएगा, वसुंधरा को हाथ लगाइएगा नीचे जमीन पे। ओम प्रत्यत्वा गता लोका देवी तम गता तम च धर्मा देवीं पवित्रं कुरु चासनम। सामने हाथ जोड़ेगा, तीर्थ को प्रणाम कीजिएगा। जय तीर्थानि पचन्ते हस्तानि कंगणा ते खाकुतहत्रयो देने वधन्वानि तन्मसीहि। अपने उल्टे हाथ में लेके सीधे हाथ में अक्षत ले लीजिए। अक्षत चावल ले लीजिए अपने उल्टे हाथ में से लेके सीधे हाथ में। देवाः शान्ति ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तरेधि यतोतः समीहते ततो न अभयं क्रोशन्नः कृपयाभ्यो भयन्नः पशुभ्यः सुशान्त भवतोः सर्वारिष्ट शांत भवतो सकलभद्रवः शांत रास्तो। अपने हाथ के अक्षत भगवान गणपति महाराज को चढ़ा दीजिएगा। ध्यानावनाते अक्षतानि मह समर्पयामि। हाथ जोड़ के प्रणाम कीजिएगा भगवान गणपति महाराज को। मैं जिन जिन देवी देवताओं का नाम बोलते आता हूँ उन देवी देवताओं को आप हाथ जोड़ के शीश झुका के प्रणाम करते जाइएगा, नमन करते जाइएगा। हाथ जोड़ के प्रणाम कीजिए। सर्वप्रथम भगवान श्री महागणाधिपते नमः। ओम लक्ष्मी नारायणाभ्याम नमः। ओम उमा महेश्वराभ्याम नमः। ओम वाणी हिरण्यगर्भाभ्याम नमः। ओम शशि भुवेंद्राभ्याम नमः। अपने इष्ट देवता का ध्यान कीजिए, जिनका आप निरंतर जप करते हो, ध्यान करते हो, उनको प्रणाम कीजिएगा। इष्ट देवताभ्यो नमः। अपने कुल के देवता का ध्यान कीजिएगा, कुल देवताभ्यो नमः। ग्राम के देवता, यहाँ के ग्राम के देवता भगवान श्री महाकालेश्वर है, भगवान श्री महाकाल को प्रणाम कीजिएगा। श्री ग्राम देवताभ्यो नमः। स्थान के देवता अपने भगवान श्री सिद्धवट महाराज है, भगवान श्री सिद्धनाथ महाराज के मंदिर में प्रणाम कीजिएगा। स्थान देवताभ्यो नमः। वास्तु देवता जो अपने घर पे विराजमान है उनको प्रणाम कीजिएगा। वास्तु देवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। अपने माता पिता के गुरु के चरणों का ध्यान कीजिएगा। माता पितर गुरु चरण कमलेभ्यो नमः। एतत् कर्म प्रधान देवता भगवान श्रीमन महागणाधिपते नमो नमः। अपने गणपति महाराज को प्रणाम किया। एतत् कर्म प्रधान देवता सांगा सपरिवाराय भगवान श्री महागणाधिपते नमः। प्रार्थना पूर्वकः नमस्करोमि। हाथ जोड़िएगा, प्रणाम कीजिएगा। पुनः उल्टे हाथ में लेके सीधे हाथ में अक्षत रखिएगा। गणपति महाराज का ध्यान कीजिएगा। गणपति चिंतयेत। हरिः ओम। ओम सुमुखाशयकदन्तश्च कदो गजकाणकः लम्बोदरश्च विघ्नो विघ्नाशो विनायकः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशेतानामानि यः परेश्वरापि विद्यारम्भे विवाहे च प्रवेशे निकपता संग्रामे संग्रश्चैव विघ्नस्तस्याते शुक्लाभरद्रं देवं शिशुवर्णं चतुर्भुजं प्रसन्नवन्नं ध्याये सर्वज्ञ पश्यन्ते अभिस्तुता सिद्ध्यतं पूजित्वा सुरासुर सर्वज्ञ तस्मै गणाधिपतये नमः। सर्वमाङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलं येषां हृदयस्थो भगवान् मङ्गलाय तनो हरि। तदेव लग्नं तदं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते ते लाभस्तेषां जयस्तेषां कुतस्तेषां प्राय येषां बिन्दी रशामरुदस्तो जनार्दनः। यत्र योगेश्वरः कृष्णो यत्र पादो धनुतः तत् भोतर भवानी यत्र चिन्तयन्तो मां ये जनाः प्रपाते तेषां रिक्तयुक्तानां योगक्षेमं पाम्यं स्मते सकलकल्याणं ते पुरुषं विनायकं कुरुम्भानो ब्रह्म विष्णु महेशः सरतरं प्रणम्यादो सर्वकार्यात् शुभकार्यात् मङ्गलकार्यात् समस्त यजमानगणः समस्त कार्यात् सिद्ध मंगल कार्य समस्त कार्यातः सिद्धयेतः। श्रीमन् महागणाधिपते नमः। ध्यानवनाते अक्षतानि समर्पयामि। हाथ जोड़ लीजिए, भगवान को प्रणाम कर लीजिएगा। प्रार्थना प्रकः नमस्करोमि इति संकल्पः। हस्ते जलमादाय, जल लीजिएगा अपने हाथ में, पानी रखिएगा, थोड़ा सा अक्षत डालिएगा, थोड़ा सा पुष्प के पकड़ डालिएगा अपने हाथ के अंदर, एक पुष्प रख लीजिएगा अपने हाथ के अंदर, लाल वाला कंकु रख दीजिएगा। हरिः ओम ॐ सूरसोमयमकालो महाभूतानि पञ्च च एते शुभाशुभ प्रोक्ता कर्मणो नवसाक्षिणः पितरविष्णुधावारो नक्षत्रष्णेव च योगशकं चैव सर्वशुभं जग्दः। ॐ विष्णोर्विष्णोर्विष्णोः श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञा ब्राह्मणोदितपराधः श्वेतवारः कल्पे सप्तमे वेवस्वद्मन्वन्तरे अष्टांशकलियुगपंचवर्णेः भूलोके जाम्बूद्वीपे आर्यावर्तनैकदेशे अवन्तिकायां विशालाक्षेत्रे महाकाल वने हर्षदीपीठे बौद्धावतारेः महाकाल वने हर्षदीपीठे क्षिप्रातटे सिद्धवट् तटे शक्तिनाम भेततीर्थे मम शक्तिनाम भेततीर्थे महामंगलमासे पुण्यमासे मासानां मासे शुभे मासानां मासे शुभे मासानां मासे शुभे कार्तिक मासे शुभपक्षम्यायामः श्रेष्ठपक्षम्यायामः शुक्लपक्षम्यां क्षुपतिथ्यायामः पञ्चम्यां महाप्रकालम्यायामः शुभवासरादितायामः बुधवासरादितायामः मम यजमानस्य गोत्रोच्चरः कश्यपगोत्रोच्चरः शुभश्रमः ग्रेबिएलः गैब्रिएलः शर्महमः मार्कण्डगोत्रोच्चरः मुरलीकृष्ण कन्दूलः शर्महमः कश्यपगोत्रोच्चरः गेब्रिएलः लूइज पेकः शर्महमः कश्यपः गोत्रोच्चरः अंशुसिंह शर्महमः वसिष्ठः गोत्रोच्चरः धर्मीन सिंह दशरथः सिंह चौहानः शर्महमः अलीमनः गोत्रोच्चरः चिरन्तन दासः चित्तरञ्जन दासः शर्महमः शाण्डिल गोत्रोच्चरः जार्ज अलीमनः गोत्रोच्चरः चिरन्तनः दासः शर्महमः शाण्डिल गोत्रोच्चरः जाय चक्रवर्तिः शर्महमः शाण्डिल गोत्रोच्चरः लीलिनः मिश्रः चक्रवर्ती शर्महमः भारद्वाजः गोत्रोच्चरः अर्नोबः बिस्वानः शर्मः कुशलः विश्वासः शर्मः कुशलः गोत्रोच्चरः युवराजः सः गलः शर्मः कौशिकः गोत्रोच्चरः राधा शर्मः कौशिकगोत्रोच्चरः ऋषवः जूजः शर्मः नेतरूपः कश्यपः गोथरामः गोत्रोच्चरः अनन्यः शर्मः कश्यपगोत्रोच्चरः अर्पितः प्रियदर्शनिः शर्मः कश्यपगोत्रोच्चरः आद्याशाः प्रियदर्शनिः शर्मः कुजलः गोत्रोच्चरः राजेश्वरिः आरः शर्मः कुजलः गोत्रोच्चरः दलवाही चन्द्रशेखरः शर्मः कश्यपगोत्रोच्चरः रितेश प्रकाशः शर्मः पेडिपलः गोत्रोच्चरः गिरिविनय रमाकान्त शर्मः कश्यपगोत्रोच्चरः धनुस्तः नक्षत्रः गौतमः आरः गोकुलः शर्मः भारद्वाजः गोत्रोच्चरः सव्यसाचिः चक्रबोर्तिः शर्मः भारद्वाज गोत्रोच्चरः सान्विः चक्रबोर्तिः शर्मः कश्यपगोत्रोच्चरः हिजः नोबीनः शर्मः कश्यपगोत्रोच्चरः कागो सुम्पिः शर्मः शाण्डिलः गोत्रोच्चरः अनार्भिः बेजः शर्मः अर्नाभिः बेजः शर्मः कश्यपगोत्रोच्चरः रजनीश कुमारः शर्मः मुदुत्तुः मुद्दुत्तुङ्गरामः गोत्रोच्चरः पोट्टिपत्तिः प्रणवतेजः श्रोमः गर्गः गोत्रोच्चरः मयङ्कजैनः श्रोमः कश्यपः गोत्रोच्चरः अश्लेषः नक्षत्रः कर्कराशिः महेशः वेणेकरः श्रमोहमः मेषः राशिः अश्विनः नक्षत्रः कश्यपः गोत्रोच्चरः शिल्पः श्रोमः मकरराशि अश्विनी नक्षत्रः कश्यपः गोत्रोच्चरः कुम्भः राशि धनिष्ठा नक्षत्रः कश्यपः गोत्रोच्चरः विधि मकर राशिः अश्विनिः नक्षत्रः कश्यपः गोत्रोच्चरः विभिः शर्महमः कुम्भः राशिः धनिष्ठः नक्षत्रः कश्यपः गोत्रोच्चरः शर्विलः शर्मम्मः कुम्भजाः गोत्रोच्चरः स्निग्धः नायिक श्रमहमः भारद्वाजः गोत्रोच्चरः हेमांशुः कदमः श्रमः अत्रिः गोत्रोच्चरः तमाल अच्युतः दासः श्रमः कौशलः गोत्रोच्चरः अविनाशः कुमारश्रमः कौशलः गोत्रोच्चरः प्रीतिकुमारः श्रमः प्रीतिकुमारीः श्रमः कश्यपः गोत्रोच्चरः आशुतोषः कट्यालः श्रमः नायरः गोत्रोच्चरः कार्तिकः राधाकृष्णन् श्रमः नायर गोत्रोच्चरः श्रीपार्वतीः एषः श्रमः महर्षिः गोत्रोच्चरः बालाबोधः श्रमः अत्रैः गोत्रः सान्विः पाटिलः शरमः मित्तलः आर्तिः मित्तलः गोत्रोच्चरः आर्तिः गुप्तः शरमः कुत्तः गोत्रः शेषुनारायणः श्रमः कुत्सः गोत्रोच्चरः श्रीवाणिः श्रमः कुत्सः गोत्रोच्चरः वेणुः श्रमः कुण्डियः गोत्रोच्चरः श्रीवल्लिः श्रमः कश्यप गोत्रोच्चरः कवलः जीतसिंह हुण्डलः शर्महमः कश्यपगोत्रोच्चरः शिरीषः धर्मपालः अघीचा श्रमः कश्यपः गोत्रोच्चरः अंकितः कीर्तनीयः श्रमः कश्यपगोत्रोच्चरः बिना कीर्तनीयः श्रमः कश्यपगोत्रोच्चरः रत्नः विश्वासः श्रमः मद्गुल्लः गोत्रोच्चरः रोनो दीपः श्रमः कश्यपगोत्रोच्चरः मेधा अशोक राउत श्रमः मेघः अशोक राउत शर्मः गर्गः गोत्रोच्चरः समीरा अभिषेक केडिया शर्मः क्षत्रिय गोत्रोच्चरः धवलः राजपूतः श्रमः क्षत्रिय गोत्रोच्चरः ममता वाला श्रमः भो धूलः गोत्रोच्चरः बोत्तः लीला राहुलः श्रमः अलीमन गोत्रोच्चरः श्री मोन्टुः पोल श्रमः अलीमन गोत्रोच्चरः श्री तुमोय पोलः श्रमः अलीमन गोत्रोच्चरः श्रीमती सिक्कः पोल श्रमः अलीमनः गोत्रोच्चरः श्री भास्करः पोल श्रमः श्री लोहितः गोत्रोच्चरः इवलीनः मोहापात्रः शर्मः लोहितः गोत्रोच्चरः गुरुप्रसाद ग्राही श्रमः कश्यप गोत्रोच्चरः समताः तिवारी श्रमः कश्यपः गोत्रोच्चरः कुमार उत्सवः तिवारी श्रमः सनज्ञः गोत्रोच्चरः शिखा मिश्रः श्रमः सनज्ञः गोत्रोच्चरः उपेन्द्रः कुमारः मिश्रः श्रमः वसिष्ठ गोत्रोच्चरः सिक्ताः तिवारी श्रमः वसिष्ठः गोत्रोच्चरः रञ्जीवः तिवारी श्रमः कश्यपः गोत्रोच्चरः हेमन्त कुमार सिंह श्रमः साई गोत्रोच्चरः एम श्रीनिवासः श्रमः जमदग्नि गोत्रोच्चरः वारुणी माल्गिः श्रमः जमदग्निः गोत्रोच्चरः विराट पदकिः श्रमः मौनः भार्गवः गोत्रोच्चरः चैत्रः जवलिः श्रमः जमदग्निः गोत्रोच्चरः विशालः शर्महोमः जमदग्निः गोत्रोशरः पद्मजः पद शर्महोमः जमदग्निः गोत्रोशरः गुन्दूरावः पदकीः शर्महोमः हरिदासः गोत्रोशरः अस्वार्थः गोरतलः शर्महोमः कौशलः गोत्रोचः दुष्यन्त कौशलः गोत्र शर्महोमः कौशलगोत्रोचः दुष्यन्त कौशलः शर्महोमः वस्यः गोत्रोचरः कृष्ण नंद रायः शर्महोमः। बोले मम आत्मनाः श्रुतिः स्मृतिः बोले पुराणोक्तः बोले वेदोक्तः बोले शास्त्रोक्तः बोले पुण्यः फलः प्राप्त्यर्थं बोले मम इच्छितः ईप्सितः कामनाः सिद्ध्यर्थम। अब जो भी कामना है समस्त यजमानों की। चलिए बोले मम आत्मनाः श्रुति स्मृतिः बोले पुराणोक्तः बोले वेदोक्तः बोले शास्त्रोक्तः पुण्यः फलः प्राप्त्यर्थं बोले ऐश्वर्याभि वृद्ध्यर्थं बोले अप्राप्तलक्ष्मी प्राप्त्यर्थं बोले प्राप्तः लक्ष्म्याः चिरकाल दीर्घकालः तवः रक्षः नाथं बोले सकलः मनः इच्छितः ईप्सितः मम कामनाः सिद्ध्यर्थम। अब जो भी कामना है आपकी एवं समस्त यजमानों की, जो उनके घर पे मंगल हो उनका भी सर्व समस्त कार्य सिद्ध हो, यजमानों का भी समस्त जो भी रोग दोष जो भी बाधा हो आ रही है उनके परिवार में, उनके कार्य क्षेत्र में, वो कोई यजमानों के स्वास्थ्य संबंधित बाधा आ रही है, कोई के यहाँ पे विवाह कार्य शुभ कार्य मंगलिक कार्य नहीं हो रहे हो, उनके यहाँ पे कोई बाधा आ रही हो, कोई कोई शत्रुओं से हानि हो रही हो, जो भी आपकी जो भी कामना है उसका ध्यान कर लीजिएगा। आप भी अपनी मनोकामना का स्मरण कीजिएगा। मम यजमानस्य सकल कामना सिद्ध्यर्थम सकल मनोरथ कामना सिद्ध्यर्थम भगवान श्री महाकालेश्वर देवता भगवान श्री सिद्धनाथ महाराज देवता सकल कामना सिद्ध्यर्थम। बोले लोके सभायां राजद्वारे बोले मम यजमानस्य समस्तः यजमानस्य कार्यक्षेत्रे व्यापारक्षेत्रे न्यायालयक्षेत्रे भूमि संबंधित क्षेत्रे समस्त कार्यक्षेत्रे राजनीति क्षेत्रे व्यवसाय क्षेत्रे सर्वत्र विजयः धनः लाभादि प्राप्त्यर्थं बोले यह जन्मने जन्मांतरे वह सकलः दुरितोपशमनार्थं बोले मम सभारस्य सपुत्रस्य सबान्धवस्य अखिलः कुटुम्बस्य सपशोः समस्तः भय व्याधि जरा पीड़ा अप मृत्युः परिहार द्वारः आयुः आरोग्य ऐश्वर्याभि वृद्ध्यर्थं मम जन्मराशे अखिलः कुटुम्बस्य व जन्मराशे शकाशादेः केचिदः विरुद्धः चतुर्थः अष्टमः बोले द्वादशः स्थानः स्थितः क्रूर ग्रह हस्तेः सूचितं शुच इष्यमाणं च यत् सर्वारिष्टं तद्विनाशः द्वारा एकादशः स्थानः बोलो स्थानः शुभः फल स्थानः स्थितः शुभः फलः प्राप्त्यर्थं पुत्रपौत्रादे संतते रवि छिन्द्र वृद्ध्यर्थं आदित्यादि नवः ग्रह अनुकूलता सिद्ध्यर्थं इंद्रादि दशः दिक्पालः प्रसन्नतः सिद्ध्यर्थं आदिदेविकः आदिभौतिकः आध्यात्मिकः त्रिविधः तापो शमः नार्थं बोले धर्म अर्थ कामः मोक्षः फलः प्राप्त्यर्थं बोले भगवानः बोले सर्वप्रथम भगवानः श्री गणपतिः पूजनः अभिषेकः उपरान्तः माताः षोडशः मातृकः देवीः स्थापनः पूजनः उपरान्तः नवग्रह देवताः स्थापनः पूजनः उपरान्तः भगवानः श्रीसर्पः मूर्तिः अभिषेकः प्राणः प्रतिष्ठाः मूर्तिः अभिषेकः नवनागः मण्डलः देवताः पूजनः सर्पः प्रतिमः अभिषेकः पूजनः हवनः आरातिक्यं महं करिष्येः। ममः समस्तः यजमानः गणः जन्मकुण्डली लग्नकुण्डली मासकुण्डली लग्नकुण्डली समस्तः दोषः रोगः पीडाः राहु केतुः जनितः पीडाः बाधाः भगवानः श्री सिद्धनाथः महाराजः गणपतिः देवताः निवारणार्थं सर्वप्रथम भगवानः श्रीगणपतिः पूजनः उपरान्तः आंशिककालसर्पदोषः पूर्णकालसर्पदोषः विधानः महं करिष्ये। जो अपने हाथ का जल है भगवान गणपति महाराज की थाली के अंदर एक तरफ साइड में छोड़ दीजिएगा। पुनः जल लीजिएगा। ओम जजाग्रतो दूरमुदयति देवं तदो सुप्तस्य तथैवैति दूरंगमं ज्योतिषां ज्योतिरेकं मनः शिव संकल्पमस्तु। पुनः जल छोड़िएगा, हाथ जोड़िएगा, भगवान श्री गणपति महाराज को प्रणाम कीजिएगा। पात्र के अंदर भगवान श्री गणपति महाराज विराजमान है। अक्षत लीजिएगा, अपने सीधे हाथ में थोड़े से अक्षत के दाने रखिएगा, भगवान श्री गणपति महाराज का ध्यान कीजिएगा। हरे ओम गणाभ्य गणपति भिच्चव नमो नमो व्रातेभ्य व्रातपति भिच्चव नमो नमो कृतेभ्य कृतपति भिच्चव नमो नमो विरूपेभ्य स्वरूपेभ्य भिच्चव नमो नमः। श्री महागणाधिपते नमः। ध्यानवानाते अक्षतानि समर्पयामि। अक्षत चढ़ा दीजिएगा भगवान के ऊपर। ध्यानवानाते अक्षतानि समर्पयामि। चार बार भगवान के ऊपर जल चढ़ाइएगा। गणपति महाराज के ऊपर पाद्योपाद्य सीधे हाथ से चम्मच से ले लेके चार बार जल चढ़ा दीजिएगा। पाद्योपाद्यम चढ़ाते आइए। हस्ते अर्घ्यम मुख्य आचमनीयम सर्वांगे तो स्नानम जलान समर्पयामि। चढ़ा दिया चार बार। चलिए अब दूध से भगवान को ओम गंगणपति नमः बोलते जाइएगा और भगवान के ऊपर दूध से जल, दूध से अभिषेक करते जाइएगा। थोड़ा थोड़ा धीरे धीरे टिपका टिपका चढ़ाते जाइएगा। मन में ओम गंगणपति नमः गंगणपति नमः बोलते जाइएगा और भगवान श्री गणपति महाराज का अभिषेक करते जाइएगा, है ना। हरि ओम ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्तमसि तमेव केवलं कर्तासि तमेव केवलं हर्तासि तमेव केवलं ब्रह्मासि त्वं साक्षादात्मासि तमेव सत्यमस्मि औतमाम वक्तारम श्रोतारम दातारम धातारम अवानिशां नमो शिष्यम उपचातोत्रातात् अवदक्षिणादात सर्वतो मां पाहि पाहि समन्तात् वाङ्मास्तं द्वितीयोऽसं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमय विज्ञानमयसि सर्वं जयन्तो तत् सर्वं जयन्तो तिषे सर्वं जयन्तो विषे सर्वं जयन्तो पतति त्वं भूमिरापो नलो तं च तवारिवाक्पदानि त्वं गुणत्रयत्र त्वमस्तात्र त्वं देहत्र त्वं कालत्र त्वं लधासोतिथ्यं त्वां शक्तित्रात्मकः त्वां योगिनो ध्याति नित्यं त्वं ब्रह्मास विष्णु समुद्र समुद्र समुद्रे सायितं सूर्यास्तं चन्द्रमासं ब्रह्म भूर्भुवः गणाजनपुरमुच्चरे वणादीन् तन्त्रमुस्रप्रत्रः अर्धेन सुतं तारणतमस्वरूपं तारणुदतमस्वरूपं गकारपरूपम् आकारो मद्रूपं सशन्तरूपम् इन्दरूपं नादसन्धानं सद्गुता सन्देहे शेषा गणेश विद्या गणकृषिः निःश्रद्गात्यन्दा गणपतिर्देवतां गणपते नमः। एकदन्ता विद्महे वक्रतुण्डादिमहे तन्नो दन्ति प्रचोदयातः। एकदन्तं चतुरहस्तं पाशं कुशधरणदं च वदमस्तविभ्राणं मूषकधेयं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धां लप्ताङ्गं रक्तपुष्पैर्पूजितं भक्तानगमनं देवं जगत्कारणं आविर्भूतं च द्रष्टादोपकतेः पुरुषात्परमेवं ध्यायति नित्यं स योगियोगिनां वरः। नमो व्रातपते नमो गणपते नमः। प्रथमपते नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशने श्रुताशीर्वादमूर्ते नमो नमः। महागणाधिपते नमो नमः। ओम गंगणपते नमो नमः। हरिः ओम ओम द्यौ शान्तिरन्तरशुगो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः शान्तिरुष्वे देवाः शान्तिब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधिः यतोतः समीहसे ततो नो अभयं कुरु शन्नः कृपयाभ्यो भयन्नः पशुभ्यः सुशान्त भवतु सर्वारिशान्तो सकलभद्रः शान्तिरस्तु शान्ति शान्ति शान्तिः। जल भर भर के जल चढ़ाते आइएगा। पुनः जल भर भर के जल चढ़ाते आइएगा। शुद्ध जल से स्नान कराइएगा। हरि ओम। हरिः ओम ओम द्यौः शान्तरन्तरशगो शान्तिः पतवे शान्तरापः शान्तरकृतयः शान्तिपतः शान्तिरुष्वे देवाः शान्तिब्रह्म शान्तिः द्रवको शान्तिः शान्तिरेव शान्तिः तामा शान्तिरेति यततः समयते ततो न भयङ्करो छिन्नः कृपयाभ्यो भयन्नः पशुभ्यः शान्तभवतो सर्वारिशान्तकलभद्रः शांतिरस्तु। दही रखा होगा तो दही से स्नान करा दीजिएगा भगवान को। चम्मच डाल दीजिएगा दही के अंदर, आज में से भर भर के भगवान के ऊपर दही चढ़ाइएगा, दही से स्नान कराइए। हरे ओम ओम दधिक्राम्णो अकारखं सुरभिनो मुखाकर्पण आयोगुकतारिकतः ओम दधिक्राम्णो अकारखं सुरभिनो मुखाकर्पण आयोगुकतारिकतः पयोदधिकतं चैव मदोष शर्करायुधं पञ्चामृतं यानितं स्नानातं प्रतिगह्यतां। हरे ओम ओम हरि ओम ओम पञ्चनद्याः सरस्वतीमपयन्तु सरस्वती तु पञ्चधातो देशे भवत्सरिताः। पानी भर के चढ़ाइएगा, पानी भर के चढ़ाइएगा, दही को नीचे रख दीजिएगा, पुनः शुद्ध जल से स्नान कराइएगा। ओम एतावान् समेमातो जायाशुपूरकः पादुका भूतानि त्रिपादस्यामृतं देवीः शुद्ध जल स्नानान्तरेण समर्पयामि, शुद्ध जल स्नानान्तरेण जलम समर्पयामि। भगवान को अपने हाथ में उठा लीजिएगा, गणपति महाराज को। तो हो गया गुरु। ये इनका दीदी का है तो उनको नीचे बैठा लेंगे वहाँ पे, है ना। उठाइएगा भगवान गणपति महाराज को अपने हाथ में, स्नान करा दीजिएगा भगवान को। ये तावान से महिमा तो जाए चुकुर का बादुजा भूतान दरपादस्या मृतन देवी। अपने हाथ में रखिएगा भगवान को, गणपति जी महाराज को। टाइट आटा रखिए, हल्दी कंकु चढ़ाइएगा भगवान के ऊपर, हल्दी कंकु चढ़ाइए भगवान के ऊपर, गणपति जी महाराज के ऊपर। त्वां गन्धर्वाघनस्वां बृहस्पतिः त्वामोघदे सोमो राजा विद्वान् दशमातमुच्यतः गन्धदोदादर्शादितविष्टां श्रीमेश्वरीं दर्भूतानां तां यः भवेष्यम्। थोड़ा सा अक्षत के दाने चढ़ा दीजिएगा भगवान के ऊपर। अक्षतानि समर्पयामि। पुष्प रखे उधर, पुष्प उठा लीजिएगा, 2-3 पुष्प ले लीजिएगा उधर से, अपने हाथ में भगवान को पुष्प चढ़ा दीजिएगा। यहाँ पे माल्याधिने सुगंध देहे मालित्यादह प्रमादह पूजातम पुष्पोयम प्रतिगृह्यताम रख दीजिएगा। आगे आगे भी रख दीजिएगा भगवान के। यहाँ पे हाथ जोड़ के भगवान को प्रणाम कीजिएगा। फल रखा हुआ वहाँ पे, फल का नैवेद्य लगाइएगा भगवान को, फल का नैवेद्य लगाइएगा। जल घुमाइएगा फल के आसपास, चम्मच में लेके जल घुमाइएगा 3 बार। ओम नाभ्यासीदंद्रको अकल्पयन। हाथ जोड़ के प्रणाम कीजिएगा कि भगवान भोजन करे सा ध्यान कर लीजिएगा। ओम प्राणाय स्वामाना सा व्याना सा उदान सा समा सा ब्रह्म ब्रह्म भूर्भुवः स्वः मानसिक धूपम आग्रह प्रत्येक दीपक अमृतमात्र नैवेद्यम समर्पयामि। 4 बार थाली के अंदर जल छोड़ दीजिएगा। उत्तरापोषाण मुख प्रक्षालन करो तरवतनाथ हिरण्य भेड़ दक्षिणा समर्पयामि। थोड़ा सा अच्छा चढ़ा दीजिएगा भगवान के ऊपर, जल से आरती उतार दीजिएगा भगवान गणपति महाराज की। ओम गणेभ्यो गणपति विचवो नमो नमो व्रातेभ्यो व्रातपति विचवो नमो नमो कतेभ्यो कतपति विचवो नमो नमो विरोपेभ्यो विश्वरूपे विचवो नमो नमः महागणाधिपते नमः। जलन आरातिकं समर्पयामि। जल छोड़ दीजिएगा। पुनः थोड़ा सा अक्षत के दाने ले लीजिएगा। ओम एकदंता विद्महे वक्रतुंडाय धीमहि तन्नो दंतिः प्रचोदयात्। भगवान को छोड़ दिएगा, हाथ जोड़ेगा, भगवान को प्रणाम कीजिएगा। बोले हे भगवान गणपति महाराज, बोले मेरे मेरे यजमान गणों के समस्त कार्य क्षेत्र में जो भी अड़चन होने आ रही है, जो भी बाधा होने आ रही है, किसी काम में रुकावट होने आ रही है, हे भगवान गणपति महाराज उन समस्त रुकावटों को दूर कीजिएगा। निर्बंधतापूर्ण मेरे यजमानों को सकल काम सिद्ध कीजिएगा। मेरे यजमानों का सकल कामना सिद्ध कीजिएगा। उनके घर में शुभ कार्य आए, मंगल कार्य आए, मंगल कार्य, विवाह कार्य, लग्न कार्य, यज्ञ कार्य आते रहे। मेरे यजमानों को ऐसा आशीर्वाद प्रदान कीजिएगा। हे भगवान गणपति महाराज, आपका आशीर्वाद मेरे यजमानों के परिवार वाले, कुटुंब वाले सबके ऊपर बनाए रखिएगा। हाथ जोड़िए, भगवान को प्रणाम कीजिए। बोले सेवा में, भाव में, भक्ति में, मंत्र में, तंत्र में, क्रिया में, पूजन में, सामग्री में किसी बात की कोई कमी कैसा रह गई हो, बोले हे गणपति महाराज क्षमा कीजिएगा, बोले आपका आशीर्वाद बनाए रखिएगा। हाथ जोड़े भगवान को प्रणाम कीजिए। पुनः जल लीजिएगा अपने हाथ में। सर्वप्रथम भगवान श्री गणपति भोजन प्रियता न मम जल छोड़िएगा थाली के अंदर। पुनः जल लेके अपने आसन के नीचे छोड़िएगा और ये जल नदी में विसर्जन करके आ जाइएगा भगवान के अभिषेक का। और थाली में वापिस से पुनः जल वापिस से भर के लेके आ जाइएगा। चम्मच के अंदर जल भरिएगा अपने। पञ्चचयते प्रोक्ता क्रमणो नवसाक्षिणः तदर्शनावारो नक्षत्रक्षणो च योगशकं चैव सर्वशमञ्जकं महामङ्गलमासमित्रमासे मासानां मासे हेतुभेः कार्तिकमासे शुक्लपक्षां मुक्षुपतिथ्यायां पञ्चम्यां महाप्रकालम्यां मम यजमानस्य सकलकामना सिद्ध्यर्थम् अहं प्रतिनिधिः सकलकामनाः सिद्ध्यर्थम् यजमानस्य कालसर्पदोषविधानः षोडशमातृकः नवग्रह देवताः नवनागमण्डलः देवताः स्थापनपूजनः मूर्ति अभिषेकः स्थापनपूजन हवन आराध्यक्यं करिष्ये। योग्यता प्राप्ति हाथ जोड़ के पुनः प्रणाम कीजिएगा। यहाँ पे 16 देवियों ने विराजमान 16 देवियों को प्रणाम कीजिएगा। यहाँ पे अपने हाथ में प्लेट उठा लीजिएगा, अक्षत के चावल के अक्षत की प्लेट अपने हाथ में उठा लीजिएगा। 16 देवियों का ध्यान करना है। 16 देवियों ने जीवन में अपने 16 संस्कार होते हैं, वैसे ये 16 देवियों ने यहाँ पे विराजमान है। हाथ जोड़ के माता भगवती का ध्यान कीजिएगा, 16 देवियों का ध्यान कीजिएगा। 16 देवियों ने यहाँ पे सुपारी के रूप में विराजमान है। मनुष्य के जीवन में 16 संस्कार होते हैं। गर्भधारण संस्कार होता है, पुंसवदन संस्कार होता है, सीमंत संस्कार होता है, यज्ञोपवीत संस्कार होता है, मुंडन संस्कार होता है, अंतिम संस्कार होता है। ऐसे 16 प्रकार के 16 संस्कार होते हैं। भगवान के जीवन में 15 ही संस्कार होते हैं। भगवान के जीवन में मृत्यु संस्कार नहीं होता है ना। तो वैसे 16 संस्कार के रूप में यहाँ पे माता भगवती 16 देवियों ने यहाँ पे विराजमान है ना। अपने हृदय से अक्षत लगाना है और यहाँ पे सुपारी के ऊपर यहाँ पे अक्षत छोड़ते जाना है। कहाँ पे? वहाँ पे सामने सुपारियों के ऊपर, है ना। 1 2 3 4 1 2 3 4 ऐसे ऐसे चलते जाएंगे अपन, है ना। सबसे पहले भगवान गणपति महाराज का ध्यान कीजिएगा, आंख बंद करके हृदय से अक्षत लगाइएगा धीरे से। हरि ओम मा ओम गणभ्यो गणपति भिचवो नमो नमो, व्रातेभ्यो व्रातपति भिचवो नमो नमो, गतेभ्यो गतपतिभ्यो नमो नमो, विरूपेभ्यो विश्वरूपेभ्यो नमो नमः। श्री महागणाधिपते नमः। ध्यानावानाते अक्षतानि समर्पयामि। अक्षत छोड़ दीजिएगा, ध्यानावानाते अक्षतानि समर्पयामि। पुनः अक्षत लीजिएगा, माता गौरी का ध्यान कीजिएगा। माता गौरे नमः, गौरी आवाहयामि स्थापयामि। माता पद्माय नमः, पद्मम आवाहयामि स्थापयामि। ओम शशि नमः, शशिम आवाहयामि स्थापयामि। ओम मेधाय नमः, मेधम आवाहयामि स्थापयामि। ओम सावित्र नमः, सावित्रम आवाहयामि स्थापयामि। ओम जयाय नमः जयम् आवाहयामि स्थापयामि। ओम विजयाय नमः विजयम् आवाहयामि स्थापयामि। ओम जयाय नमः जयम् आवाहयामि स्थापयामि। ओम देवसेनाय नमः देवसेनम् आवाहयामि स्थापयामि। ओम स्वदा ओम स्वाहाय नमः स्वाहम् आवाहयामि स्थापयामि। ओम मात्राय नमः मात्रम् आवाहयामि स्थापयामि। ओम लोकमात्राय नमः लोकमात्रम् आवाहयामि स्थापयामि। ओम धते नमः धतिम् आवाहयामि स्थापयामि। ओम पुष्टि नमः पुष्टिम् आवाहयामि स्थापयामि। ओम तुष्टे नमः तुष्टिम् आवाहयामि स्थापयामि। आत्मनः कुलदेवे नमः आत्मनः कुलदेवे नमः आवाहयामि स्थापयामि। पुनः अक्षत लीजिएगा अपने हाथ में, हृदय से लगाइएगा। पुनः अक्षत समस्त 16 माताओं का ध्यान कीजिएगा आग बंद करके। गौरी पद्मा शुचि मेधा सावित्री विजया जया देवसेना सुधा स्वाहा मात्र लोक मात्र धति तुष्टि ददा तुष्टि आत्मनः कुलदेवे नमः आवाहयामि स्थापयामि। चढ़ा दीजिएगा ऐसे ऐसे मंडल पे आवाहयामि स्थापयामि। नवग्रह देवता विराजमान है, ऐसे बैठे बैठे नवग्रह देवता का ध्यान करना है ना। नवग्रह देवता का स्मरण कीजिएगा आंख बंद करके। नवग्रह देवता का ध्यान कर लीजिएगा आंख बंद करके। नवग्रह देवता का स्मरण कीजिएगा। ऊपर 20 सेंटर में 7 घोड़े के ऊपर विराजमान सूर्य देवता विराजमान है, 7 घोड़े के ऊपर ध्यान कीजिएगा। भगवान श्री सूर्य का स्मरण कीजिएगा। हरि ओम ओम जपाकुसुम संकाशम काश्यपेयम महादुतिम तमोरिं सर्वपापघ्नं प्रणतोऽस्मिन् दिवाकरं मध्ये सूर्याय नमः सूर्यम् आवाहयामि स्थापयामि। छोड़ दीजिएगा वहाँ पे अक्षर 7 घोड़े के ऊपर। भगवान श्री चंद्र का ध्यान करना है। भगवान चंद्र का ध्यान करना है। यहाँ पे भगवान श्री चंद्र का स्मरण कीजिएगा आंख बंद करके, है ना। भगवान श्री चंद्र का ध्यान कीजिएगा। दधि शंकर तुषाराभम शिरोदारण सन्निभम नमामि शशिनम सोमम शंभोर मुकुट भूषणम। श्री चंद्राय नमः चंद्रमा आवाहयामि स्थापयामि है। उनके नीचे ठीक उनके नीचे भगवान श्री भूम देवता भगवान श्री अंगारेश्वर देवता का ध्यान कीजिएगा। धरण्य गर्भम भूतम विद्युत कांति धरण्य गर्भम भूतम विद्युत कांति समप्रभम कुमारम शक्ति हस्तम च मंगलम प्रणमाम्यहम। श्री भूमम आवाहयामि स्थापयामि। बुद्ध भगवान सामने कोने में उधर है ना, उधर उस कोने में है ना, इधर की लाइन में सबसे इधर ऊपर वाला कोने में भगवान श्री बुद्ध का ध्यान कीजिएगा। प्रियंगु कलिका श्यामम रूपेण प्रतिमं बुधम सौम्यम सौम्य गुणोपेतम तम बुधम प्रणमाम्यहम। श्री बुधाय नमः बुधम आवाहयामि स्थापयामि। उसके ठीक नीचे भगवान श्री गुरु का ध्यान किया। देवानां च ऋषीणां च गुरु कांचन सन्निभम बुद्धिभूतम त्रिलोकेशम तम नमामि बृहस्पतिम। श्री बृहस्पति नमः बृहस्पतिम आवाहयामि स्थापयामि। भगवान श्री सूर्य के ठीक ऊपर भी सेंटर में भगवान श्री शुक्र विराजमान है। भगवान श्री शुक्र का ध्यान कीजिएगा। भगवान श्री शुक्र का ध्यान कीजिएगा। भगवान श्री शुक्र का ध्यान कीजिएगा। हिम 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 मुकुंद मृणालाभम दैत्यानां परमं गुरुम सर्वशास्त्र प्रवक्तारं भार्गवं प्रणमाम्यहम्। श्री शुक्राय नमः शुक्रम आवाहयामि स्थापयामि। भगवान श्री शनि का ध्यान कीजिएगा। सबसे नीचे 7 घोड़ों के नीचे भी सेंटर में 2 लाइन के बीच में भगवान श्री शनि महाराज विराजमान है। नीलांजन समाभासम रविपुत्रम यमाग्रहम छाया मातरण संभूतम तम नमामि शनिश्चरम। चढ़ाइएगा। शनिश्चराय नमः आवाहयामि स्थापयामि। राहु देवता भगवान श्री राहु देवता का ध्यान कीजिएगा। भगवान श्री राहु देवता का स्मरण कीजिएगा। अर्धकायम महावीर्यम चंद्रादित्य विमर्दनम सिंहिका गर्भ संभूतम तम राहु प्रणमाम्यहम। श्री राहु देवताभ्यो नमः आवाहयामि स्थापयामि। केतु देवता उधर के साइड में केतु देवता का ध्यान कीजिएगा। पलाश पुष्प संकाशम तारका ग्रह मस्तकम रौद्रम रौद्रात्मकम घोरम तम केतु प्रणमाम्यहम। चढ़ा देगा। केतुवे नमः केतुम आवाहयामि स्थापयामि। नवग्रह देवता का ध्यान कीजिएगा। समस्त नवग्रह देवताभ्यो नमः आवाहयामि स्थापयामि। अब यहाँ पे सामने नौ नाग मंडल विराजमान है। नौ नाग मंडल का ध्यान कीजिएगा। हृदय से लगाइएगा। हरि ओम ओम नमोस्तु सर्पेभ्यो जय के च पृथिवी मनोज अंतरिक्षे जय देवतेभ्यः सर्पेभ्यो नमः। श्री अनंताय नमः अनंतम आवाहयामि स्थापयामि। भगवान श्री वासुके नमः वासुकम आवाहयामि स्थापयामि। चढ़ाइए। शंकाय नमः शंकम आवाहयामि स्थापयामि। पद्माय नमः पद्मम् आवाहयामि स्थापयामि। कमलाय नमः कमलम् आवाहयामि स्थापयामि। कर्कोटकाय नमः कर्कोटकम् आवाहयामि स्थापयामि। अश्वधराय नमः अश्वधरम् आवाहयामि स्थापयामि। शङ्खपालाय नमः शङ्खपालम् आवाहयामि स्थापयामि। काल्याय नमः तक्षकाय नमः पिङ्गलाय नमः आवाहयामि स्थापयामि। नागमाता मनसा देवी नमः आवाहयामि स्थापयामि। हाथ जोड़िए प्रणाम कीजिएगा, प्रार्थना पूर्वक नमस्कार। एक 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 पुष्प लेते आना, एक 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 पुष्प है नहीं चढ़ाते आना है। उधर खिसक जाओ थोड़ा सा, ये अपने लोटे वोटे सब इधर रख दो, थाली के अंदर रख लो, यहाँ पे दूध की कटोरी अंदर कर दो धीरे से, बस चढ़ाते आइए एक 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 पुष्प लाइन से माता जी के यहाँ पे चढ़ाते आइए। यहाँ पे फ्रंट से चढ़ाते आइए, चढ़ाते आइए एक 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 पुष्प। हरि ओम ओम गौरी पद्मा शची मेधा सावित्री विजया जया देवसेना सुधा स्वाहा। मात्रः लोकमात्रः धति तुष्टि धति पुष्टि तथा तुष्टि आत्मनः कुलदेवे नमः। गौरी पद्मा शची मेधा सावित्री विजया जया देवसेना सुधा स्वाहा। मात्र लोकमात्रः धति पुष्टि तथा तुष्टि आत्मनः कुलदेवे नमः। गौरी पद्मा शची मेधा सावित्री विजया जया देवसेना सुधा स्वाहा। मात्र लोकमात्रः धति पुष्टि तथा तुष्टि आत्मनः कुलदेवे नमः। वायामि स्थापयामि। नवग्रह देवता के यहाँ पे मेरे को देते जाइए, इधर में चढ़ाते जाऊंगा। ओम सूर्याय नमः सूर्यमावाहयामि स्थापयामि। ओम चंद्राय नमः चंद्रमावाहयामि स्थापयामि। ओम भूमाय नमः भूममावाहयामि स्थापयामि। ओम बुधाय नमः बुधमावाहयामि स्थापयामि। ओम बृहस्पते नमः बृहस्पतिमावाहयामि स्थापयामि। ओम शुक्राय नमः शुक्रमावाहयामि स्थापयामि। ओम शनिश्चराय नमः शनिश्चरमावाहयामि स्थापयामि। ओम राहवे नमः राहुमावाहयामि स्थापयामि। ओम केतवे नमः केतुमावाहयामि स्थापयामि। चलिए चढ़ाइए यहाँ पे। अनंताय नमः अनंतमावाहयामि स्थापयामि। वासुके नमः शंकाय नमः शंकाय नमः पद्माय नमः कमलाय नमः। मैं जमा दूंगा। धृष्टाय नमः शंखपालाय नमः काल्याय नमः तक्षकाय नमः आवाहयामि स्थापयामि। नागमाता मनसा देवी नमः आवाहयामि स्थापयामि। एक पुष्पो चढ़ा दिएगा। नागमाता मनसा देवी नमः आवाहयामि स्थापयामि। हाथ जोड़िए प्रणाम कीजिएगा, प्रार्थना पूर्वक नमस्करोमि। नहीं है आप लोगों को समझ से यजमानों का नाम होता है। अग्रकर्मणिः सर्प स्थापनः पूजनं च करिष्ये। छोड़िए जल, सर्प स्थापन करेंगे आप समस्त यजमानों के नाम से गोत्र बोल के। मम यजमानस्य अलिमनः गोत्रोच्चाराः मम यजमानस्य चिरन्तन दास शर्मोहमः सर्प स्थापयामि। शाण्डिल्य गोत्रोच्चारः जाय चक्रवर्तिः शर्मोहमः भारद्वाज गोत्रोच्चारः अर्णोब विश्वासः शर्मोहमः कुशलः गोत्रोच्चारः युवराजः सहगलः श्रोमः कश्यप गोत्रोच्चारः अर्पितः प्रियदर्शनिः श्रोमः कुजलः कुजलः गोत्रोच्चारः राजेश्वरिः आरः श्रोमः कश्यप गोत्रोच्चारः रितेश प्रकाशः श्रोमः पेडीपलः गोत्रोच्चारः गिरि विनय रमाकान्तः श्रमोहमः कश्यप गोत्रोच्चारः हेज नोबीनः श्रमोहमः कश्यप गोत्रोच्चारः रजनीशः कुमारः शर्मोहमः कुम्भजः गोत्रोच्चारः स्निग्धा नायिकः शर्महमः कौशलः गोत्रोच्चारः अविनाशः कुमारः शर्महमः कश्यप गोत्रोच्चारः आशुतोषः कटियालः श्रोमः नायर गोत्रोच्चारः कार्तिकः राधाकृष्णः श्रोमः अत्रः गोत्रोच्चारः नायरः गोत्रोच्चारः कार्तिकः राधाकृष्णन् श्रमः अत्रः गोत्रोच्चारः सान्विः पाटिलः श्रमः कुत्सः गोत्रोच्चारः शेषु नारायण श्रमः कश्यप गोत्रोच्चारः शिरीषः धर्मपालः अधिचाः श्रमः अघिचाः श्रमः कश्यप गोत्रोच्चारः मेघः अशोकः राउत श्रमः क्षत्रिय गोत्रोच्चारः धवलः राजपूतः श्रमः लोहितः क्षत्रिय गोत्रोच्चारः धवल राजपूतः श्रमः लोहितः गोत्रोच्चारः इवलीनः मोहापात्रः शर्मः कश्यपः गोत्रोच्चारः समितः तिवारीः श्रमः कश्यपः गोत्रोच्चारः हेमन्तः कुमारः सिंह श्रमः कौशलः गोत्रोच्चारः दुष्यन्तः कौशलः दुष्यन्तः कौशलः श्रमः वत्स्यः गोत्रोच्चारः वत्स्यः गोत्रोच्चारः कृष्णानंदरायः श्रमः। समस्त यजमानों के दोषों के निवारण हेतु सर्पों का स्थापन सकल यजमानों के समस्त यजमान एवं सकल यजमानों के दोषों के बाधाओं के निवारण हेतु अवंतिका तीर्थ में सिद्धवट घाट पर तीर्थ स्थल पर समस्त यजमान सकल यजमानों के दोषों के निवारण हेतु यहाँ पे सर्पों का स्थापन होने जा रहा है एवं अभिषेक होगा। हाथ जोड़ के प्रणाम कीजिए। अक्षत लीजिएगा, पुनः हृदय से लगाइएगा, अपने हृदय से अपने हाथ में प्लेट उठा लीजिएगा, अपने हाथ में प्लेट उठा लीजिएगा, हृदय से लगाइएगा। हरि ओम ओम नमो सर्पेभ्यो जय के चिपतवे मनोज अंतरिक्षे जय दिवितेभ्यः सर्पेभ्यो नमो नमः। श्री सर्पदेवताभ्यो नमः। आवाहयामि स्थापयामि। छोड़ दीजिएगा। हरि ओम ओम नमः सर्पेभ्यो जय के चिपतवे मनोज अंतरिक्षे जय दिवितेभ्यः सर्पेभ्यो नमः। श्री सर्पदेवताभ्यो नमः। आवाहयामि स्थापयामि। पुनः हृदय से अक्षत लगाइएगा। अपने जैसे अपने अंदर जीव है वैसे सर्पों के अंदर भी जीव है, वैसे ध्यान कीजिएगा। ओम नमस्ते सर्पेभ्यो जय के चिपतवे मनोज अंतरिक्षे जय दिवितेभ्यः सर्पेभ्यो नमो नमः। आवाहयामि स्थापयामि। पुनः जैसे अपने अंदर मन है वैसे इनके अंदर भी मन आवे। सर्प देवताओं के अंदर ध्यान कीजिएगा। ओम नो ओम मनोज्योत जुगतामा जैसे बृहस्पतिर्जन्य मिमन्तनो तृष्णु धातु विश्वे देवासे मादयन्ताम। ओम प्रतिष्ठा सर्प देवताभ्यो नमः आवाहयामि स्थापयामि। ओम जैसे अपने अंदर जीव है वैसे इनके अंदर भी जीव आवे, ऐसा ध्यान कीजिएगा। नमोऽस्तु सर्पेभ्यो जय केशपतिवे मनोज अंतरिक्षे जय द्वितेभ्यः सर्पेभ्यो नमः। श्री सर्प देवताभ्यो नमः। यह जीव स्थापितः आवाहयामि स्थापयामि। पुनः सर्पों का ध्यान कीजिएगा, समस्त सर्प देवता का स्मरण कीजिएगा। अनंतः वासुके नमः एवं सर्प देवताभ्यो नमः। नाग माता मनसा देवे नमः। तक्षकाय नमः आवाहयामि स्थापयामि। हाथ जोड़े प्रणाम कीजिएगा। प्रातः पूर्वक नमस्करोमि। चाय व जल चढ़ाइएगा, चाय व जल चढ़ाइए समस्त सर्पों के ऊपर। पाद्योपाद्यम हस्त्योर्घ्यम मुखाचमन सर्वांगे स्नानम जलम समर्पयामि। दूध की कटोरी उठा लीजिएगा, अपने हाथ में रख लीजिएगा, दूध से अभिषेक करते जाइएगा। मन में ओम सर्पाय नमः, ओम सर्पदेवाय नमः, ओम सर्पाय नमः, ओम नमः शिवाय नमः बोलते जाइएगा और सर्प देवता का अभिषेक करते जाइएगा। हरि ओम ओम द्यौः शांतरंतरशको शांतिः पृथिवी शांतिरापः शांतिरोगदेः शांतिः वनस्पतयः शांतिर्विश्वे देवाः शांति ब्रह्म शांतिः सर्वको शांतिः शांतिरेव शांतिः रामा शांतिरेति यतोतः समीहते ततो न भयं कुरु शन्नः कृपयाभ्यो भयं नः पशुभ्यः शांत भवतु सर्वाणि शांतकल्पद्रः शांतिरस्तु। हरिः ओम अहं सहस्रशीर्षकः पुरकः सहस्राक्षः सहस्रपातः भूमिगो सर्वतस्पतोऽङ्गुलं पुरकः वेदगोसर्वभूतं च भाव्यं मौतामतस्येशानो जतन्नेनाद्रवहति तामानतमहिमातो यायाशुभूर्कः वास्या भूतायन्त्रपादस्य अमृतं दिवि त्रिपादोत्पृकः पादोऽस्यः भवत्पुनः ततवकं क्रामसाचनानशने अभि ततो विराड जात विराजो अधिपूर्वकः तजातो अत्यरिचतवशात् भूतौ पुरः तत्त्वन्तिन्यः सर्वतः सर्वतः पशुता शुक्रे वायुव्यानारण्य ग्राम्या च यत् तस्माद्दिनः सर्वतरेशः सामान्येन्द्रे छन्दागुन्दे तस्मात् तस्मात् दशाजायन्त भयदतः गावने तस्मात् तस्मात् जाता अजावयः तञ्जन् प्रकृप्रोक्षन् जातवन्तः देवा अयजन्तु किं बाहु किं रूपादावचेत् ब्राह्मणोत मुखमासि बाहु बाहुराजन्यः कृतः ऊरूतदशदेशाः बृहङ्गशूद्रो जातः चन्द्रमा मन्दनो जातक्षोः सूर्यो जातः श्रोत्र द्वायुषुपाशुकादिज्ञातनाभ्याः शरदिभिः सप्तासन् प्रदेशैः सप्तसमिदाकृताः देवतन्वानपदन्तुर्गं पशुं जज्ञेन जनन्त देवतान् सन्नते हनाकमहिमानः तन्नतरपूर्वे साध्याः सन्ति देवाः सम्मृताः पतिव्रताजुष्मकर्मणः समर्थाग्रे तस्तष्टाभितत्रपमेतदेवतमाजानमग्रे वेदाहमेतं परस्तात्मन्यः पन्था विद्याय प्रजापतिगर्भान्तर्यायमानो बहुधा वयाते तस्य ज्योतिर्ब्रह्म तस्मन् तत्त्वं ज्योतिपातपति ज्योतिपदं पुरोहिता पूर्वो जो देवेभ्यो जातो नमरुचा ब्राह्मण ब्राह्मण रुचं ब्राह्मणन्तो देवाग्रतन यथैवं ब्राह्मणो जातः देवासन् शेषते बहुरात्रे पार्श्वे नक्षत्राणि रूपं शुनाक्तं षण्घाणं मुम्बैघाण सर्वलोकं मयिघाणाः नमः सर्पेभ्यो जय केशपतिभ्यो नमः जय अंतरिक्षे जय देवतेभ्यः सर्पेभ्यो नमः। चढ़ा दीजिएगा, पूरा पूरा दूध चढ़ा दीजिएगा भगवान के ऊपर। सीधे हाथ से आचमनी को रख दीजिएगा, सीधे हाथ से चढ़ा दीजिएगा समस्त दूध। बस थोड़ा सा दूध बचा लीजिएगा भगवान भोग लगाने के। पयः पतिं पयो कति कुमयं पयोदाः पयसतिः पतिशः सन्तु मह्यम पया स्नानात्रेण समर्पयामि। रख दीजिएगा कटोरी को नीचे, जल से स्नान करा दीजिएगा। पुनः भगवान के ऊपर दो बार जल चढ़ा दीजिएगा। एतावान से महिमा तो जाए शुक्र पादशा दिव्य दही से स्नान करा दीजिएगा भगवान को। थोड़ा सा दही लेके छोड़ दीजिएगा भगवान के सामने, छोड़ दीजिएगा यहाँ पे, हाँ छोड़ दो। ओम दधिग्रामणो मुखाकर्पण आयुगुगिता रीगतः दधि स्नानांतरेण समर्पयामि। पंचामत स्नानांतरेण समर्पयामि। भर के चढ़ा दीजिएगा। पंचामत स्नानांतरेण समर्पयामि। पुनः शुद्ध जल स्नानांतरेण समर्पयामि। भगवान की पूजन कर दीजिएगा। हल्दी कंकु इत्यादि सब सामग्री भगवान के ऊपर चढ़ा दीजिएगा। अच्छे चिमटी भर भर के चढ़ा दीजिए अच्छे। त्वां गंधर्वा स्वाम विद्वां बृहस्पतिः त्वां मोघते सोमो राजा विद्वान् तस्मात् मुच्यत गन्धत्वात् दशान्ति पुष्टां करिष्यिम् ऐश्वर्यं सर्वभूतानां तां यो पवेश्यम्। त्वां गंधर्वा स्वाम विद्वां बृहस्पतिः त्वां मोघते सोमो राजा विद्वान् तस्मात् मुच्यत। पुष्प चढ़ा दीजिएगा। माल्याधेन सुगन्धेः पूजा तम पुष्पोऽयं प्रतिगृह्यतां भवानी पुष्पाणि समर्पयामि। बस ये दूध की कटोरी भगवान के सामने रख दीजिएगा यहाँ पे, और भगवान को दूध की कटोरी का जो दूध भरा हुआ है इसके अंदर भोग लगा दीजिएगा। ऐसे ही बैठे बैठे दूध के कटोरे के आसपास 3 बार जल घुमा दीजिएगा। ओम नाभ्या ध्यान लोका जल छोड़ दिएगा। भगवान भोजन कर ध्यान कर लिएगा। प्राण स्वापान स्वाव्यान स्वादान समास ब्रह्म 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 मध्य नैवेद्यम समर्पयामि। हाथ जोड़ लिए भगवान को प्रणाम कीजिएगा कि आपको पया का दूध का भोग लगा, बोले है भगवान इसको ग्रहण कीजिएगा, मान्य कीजिएगा, स्वीकार कीजिएगा। हाथ जोड़ के प्रणाम कीजिएगा। भगवान श्री अग्निनारायण देवता का ध्यान कीजिएगा, आंख बंद करके स्मरण कीजिएगा। भगवान अग्निनारायण देवता का स्मरण कीजिएगा, आंख बंद करके अग्निनारायण देवता भगवान का ध्यान कीजिएगा। अग्निनारायण देवता का स्मरण कीजिएगा, आंख बंद करके। हरि ओम ओम अग्नि देवता, वासो देवता, सूर्य देवता, चंद्रमा देवता, वसव देवता, रुद्रा देवता, अत्ता देवता, मतो देवता, विश्व देवा देवता, भैरव देवता, वरुणो देवता, श्री अग्निनारायण देवताभ्यो नमः। आवाहयामि, स्थापयामि। चढ़ाइएगा यहाँ पे अग्निनारायण देवताभ्यो नमः। आवाहयामि, स्थापयामि। हाथ जोड़िएगा, भगवान श्री सिद्धवट महाराज को प्रणाम कीजिएगा। मृत्युंजय रुद्राय नीलकंठाय शम्भय अमृतेशाय सर्वाय महादेवाय ते नमः। माता क्षिप्रा को प्रणाम कीजिएगा। क्षिप्रा सर्वपुण्याय ब्रह्म हत्या पाहण्यवंतिका विशेषेण क्षिप्रात्रवाणी भगवान श्री सिद्धवट महाराज को प्रणाम कीजिएगा। सामने मंदिर में प्रार्थना है प्रकह नमस्कार में हवन सामग्री लीजिएगा अपने हाथ के अंदर, थोड़ी थोड़ी सामग्री लेके भगवान अग्नि के मुख में डालना है ना। मुंह से स्वाहा बोलना जरूरी है ना। तो ध्यान कीजिएगा। हरि ओम हरि ओम ओम गणभ्यो गणपतिभ्यो नमो नमो व्रातेभ्यो व्रातपतिभ्यो नमो नमो गतभ्यो गतपतिभ्यो नमो नमो विरूपेभ्यो रूपेभ्यो नमो नमः महागणाधिपते नमः स्वाहा। ओम गणानां त्वा गणपति को हवामहे, प्राणां त्वा प्रपद को हवामहे, निधीनां त्वा निधिपति को हवामहे, मतो मम आहमयादि कृपतमात्मयादि कृपतम् स्वाहा। ओम गंगणपते नमः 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 स्वाहा। गोरे नमः स्वाहा। ओम मेधाय नमः स्वाहा। ओम गोरे नमः स्वाहा। ओम पद्माय नमः स्वाहा। ओम शचे नमः स्वाहा। ओम मेधाय नमः स्वाहा। ओम सावित्रे नमः स्वाहा। ओम विजयाय नमः स्वाहा। ओम जयाय नमः स्वाहा। ओम देवसेनाय नमः स्वाहा। ओम स्वधाय नमः स्वाहा। ओम स्वाहाय नमः स्वाहा। ओम मात्राय नमः स्वाहा। ओम लोकमात्राय नमः स्वाहा। ओम धते नमः स्वाहा। ओम पुष्टे नमः स्वाहा। ओम तुष्टे नमः स्वाहा। ओम आत्मनः कुलदेवे नमः स्वाहा। हरि ओम ओम हरि ओम हरि ओम ओम गौरी पद्मा श्री मेधा सावित्री विजया जया देवसेना सुधा स्वाहा। मात्रः लोकमात्रः धति पुष्टि तथा तुष्टि आत्मनः कुलदेवे नमः स्वाहा। षोडश मातृका देवे नमः स्वाहा। षोडश मातृका देवे नमः स्वाहा। षोडश मातृका देवे नमः स्वाहा। गौरे नमः स्वाहा। पद्माय नमः स्वाहा। ओम शुचे नमः स्वाहा। ओम मेधाय नमः स्वाहा। ओम अम्बे अंबिके बालिके नमः काम काम पीलवासिनी नमः स्वाहा। ओम सावित्रे नमः स्वाहा। ओम सावित्रे नमः स्वाहा। ओम सावित्रे नमः स्वाहा। ओम सावित्रे नमः स्वाहा। ओम विजयाय नमः स्वाहा। ओम जयाय नमः स्वाहा। ओम देवसेनाय नमः स्वाहा। ओम स्वधाय नमः स्वाहा। ओम स्वाहाय नमः स्वाहा। ओम मात्राय नमः स्वाहा। ओम लोकमात्राय नमः स्वाहा। लोकमात्राय नमः स्वाहा। ओम धति नमः स्वाहा। ओम पुष्टि नमः स्वाहा। ओम तुष्टि नमः स्वाहा। ओम आत्मनः कुलदेवे नमः स्वाहा। ओम श्रीशते लक्ष्मीशपत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमिशनो व्याक्तम् ईशन्यहाण मुम्बईहाण सर्वलोकं मयिहाण स्वाहा। नवग्रह देवता की आहुति डालनी है। हरि ओम हरि ओम ओम आकर्षणतावर्तमानो निवेशन्न मृतं च हिरण्येन सविता सेना देवो जाति भुवनानि पश्यन्न स्वाहा। मध्ये सूर्याय नमः स्वाहा। मध्ये सूर्याय नमः स्वाहा। मध्ये सूर्याय नमः स्वाहा। मध्ये सूर्याय नमः स्वाहा। ओम दधि दधि शङ्खशुषाराभं शिरोदाण्य सन्निभं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं श्री चन्द्राय नमः स्वाहा। श्री सोमाय नमः स्वाहा। श्री सोमाय नमः स्वाहा। ओम हरि ओम ओम धरणेगणभूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यं स्वाहा। श्री भौमाय नमः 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 स्वाहा। हरि ओम धरणीकृतं भूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्वाहा। श्री भौमाय नमः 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 स्वाहा। हरि ओम। भगवान श्री बुद्ध की। प्रियंगु श्यामं रूपेण प्रियंगु कलिका श्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्य गुणोपेतं तं बुधं प्रणमाम्यम्म स्वाहा। श्री बुधाय नमः स्वाहा। श्री बुधाय नमः स्वाहा। श्री बुधाय नमः स्वाहा। देवानां च ऋषीणां च गुरुकाञ्चन सन्निभं बुद्धिं भूतं बुद्धिभूतं त्रिलोकेशं तं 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 नमामि बृहस्पतिं म स्वाहा। श्री बृहस्पते नमः स्वाहा। श्री बृहस्पते नमः स्वाहा। श्री बृहस्पते नमः स्वाहा। श्री बृहस्पते नमः स्वाहा। हिं मुकुन्द मृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्र प्रवक्तारं तं तं भार्गं प्रणमाम्यहं म स्वाहा। सर्वशास्त्र प्रवक्तारं भार्गवं प्रणमाम्यहं म स्वाहा। श्री शुक्राय नमः स्वाहा। श्री शुक्राय नमः स्वाहा। श्री शुक्राय नमः स्वाहा। नीलांजन समाभासं रविपुत्रं यमागयं छायामातर्ण संभूतं तं नमामि शनिश्चरं म स्वाहा। श्री शनिश्चराय नमः स्वाहा। श्री शनिश्चराय नमः स्वाहा। श्री शनिश्चराय नमः स्वाहा। श्री शनिश्चराय नमः स्वाहा। अर्धकाय महावीर्यं चन्द्रादित्य विमर्दनं सिंहिका गर्भसंभूतं तं राहुं प्रणमाम्यहं। श्री राहवे नमः स्वाहा। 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 केतु पलाश पुष्प संकाशं तारकाग्रहमस्तकं रोन्द्रं रोन्द्रात्मकं घोरं तं केतु प्रणमाम्यहं म स्वाहा। श्री केतवे नमः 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 स्वाहा। श्री नवग्रह देवताभ्यो नमः स्वाहा। श्री नवग्रह देवताभ्यो नमः स्वाहा। श्री नवग्रह देवताभ्यो नमः स्वाहा। हरिः ओम ओम हरे ओम ओम नमः सर्पेभ्यो जय के च पृथिवी मनोजा अंतरिक्षे जय दिवितेभ्यः सर्पेभ्यो नमः स्वाहा। श्री अनंताय नमः स्वाहा। श्री वासुके नमः स्वाहा। श्री शंकाय नमः स्वाहा। श्री पद्माय नमः स्वाहा। श्री कमलाय नमः स्वाहा। श्री कर्कोटकाय नमः स्वाहा। श्री अश्वत्थाय नमः स्वाहा। श्री धृतराष्ट्राय नमः स्वाहा। श्री शंखपालाय नमः स्वाहा। श्री काल्याय नमः स्वाहा। श्री तक्षकाय नमः स्वाहा। श्री पिंगलाय नमः स्वाहा। श्री पिंगलाय नमः स्वाहा। श्री पिंगलाय नमः स्वाहा। हरिः ओम ओम नमः सर्पेभ्यो जय के च पृथिवी मनोज अंतरिक्षे जय दिवितेभ्यः सर्पेभ्यो नमः स्वाहा। श्री सर्पदेवताभ्यो नमः स्वाहा। ओम अनंताय नमः स्वाहा। ओम पिंगलाय नमः स्वाहा। ओम श्री पिंगलाय नमः स्वाहा। और सिद्धनाथ महाराज की। ओम ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव मृत्योर्मुक्षीमामृतात् स्वाहा। श्री सिद्धवडेश्वराय नमः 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 स्वाहा। हरिः ओम माता शिप्रा की। हरिः ओम मां शिप्रा सर्वत्र पुण्यायां ब्रह्महत्य पारणे वन्दिकायां विशेषेण शिप्रा उत्तरवाहिनी माताभ्यो नमः स्वाहा। श्री शिप्राय नमः स्वाहा। श्री शिप्राय नमः स्वाहा। श्री शिप्राय नमः स्वाहा। ओम त्र्यंबकं यजामहे सुगन्धिं पुष्पवदनं उर्वारुकमिव मृत्योर्मुक्षीमामृतात् स्वाहा। श्री बाणेश्वराय नमः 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 श्री बाणेश्वराय नमः स्वाहा। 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 हरिः ओम ओम नमः सर्पेभ्यो जय जय च पृथिवी मनोज अंतरिक्षे जय दिवितेभ्यः सर्पेभ्यो नमः स्वाहा। ओम नमः सर्पेभ्यो जय जय च पृथिवी मनोज अंतरिक्षे जय दिवितेभ्यः सर्पेभ्यो नमः स्वाहा। श्री सर्पेभ्यो नमः स्वाहा। श्री अनंताय नमः स्वाहा। श्री अनंताय नमः स्वाहा। श्री अनंताय नमः स्वाहा। श्रन्ताय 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 नमः स्वाहा। वासुके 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 नमः स्वाहा। शङ्काय नमः स्वाहा। शङ्काय नमः स्वाहा। शङ्काय नमः स्वाहा। शङ्काय नमः स्वाहा। पिङ्गलाय नमः स्वाहा। पिङ्गलाय नमः स्वाहा। पिङ्गलाय नमः स्वाहा। पिङ्गलाय नमः स्वाहा। अश्वत्थराय नमः स्वाहा। अश्वत्थराय नमः स्वाहा। अश्वत्थराय नमः स्वाहा। चलिए पूर्ण। भ्यो जय के च पृथिवी मनोज अंतरिक्षे जय दिवितेभ्यः सर्पेभ्यो नमः स्वाहा। पूर्णादरुपरापतः पूर्णा पुनरापदा वहने स्वाहा। हाथ जोड़िए प्रणाम कीजिएगा। प्रार्थना प्रकह नमः। जल घुमा दीजिएगा अग्निनारायण देवता के बाहर। हाथ में ले लो जल, सीधे हाथ में लेके घुमा दीजिए 3 बार जल। अग्नि देवता, वासो देवता, सूर्य देवता, चंद्रमा देवता, वसो देवता, रुद्रा देवता, अद्धा देवता, उत्तर देवता, श्वेत देवा देवता, भैरव देवता, वरुण देवता। सीधे उंगली से जल छोड़ दीजिए जमीन पे, उंगली से हाथ जोड़, हाँ जमीन पे जल छोड़ दो उंगली से, हाथ जोड़े प्रणाम कीजिए। थोड़ा सा अक्षत अपने हाथ में ले लीजिए। बोले हे अग्निनारायण देवता, बोले हे यज्ञ देवता, बोले हे लग्न देवता, बोले मैंने जिन जिन देव देवताओं को आपके माध्यम से आहुति दी है उन उन देव देवताओं तक आहुति पहुंचाने की कृपा करना। बोले हे भगवान श्री अग्निनारायण देवता, मेरे सकल समस्त यजमानों के समस्त रोग दोष काया से वाचा से इस जन्म के पूर्व जन्म के बाल्य अवस्था के जो दोष उन्होंने करने में आ गए उस दोषों को इस अग्नि में जला के भस्म करना। बोले मेरे यजमानों के समस्त पापों को भस्म करना। बोले समस्त रोगों को इस अग्नि में भस्म करना। बोले अग्निनारायण देवता, मेरे यजमानों के घर पे शुभ कार्य, मंगल कार्य, विवाह कार्य हमारे घर पे आ गए तो पुनः आपका ध्यान आवाहन करेंगे, पुनः आप आके विराजमान होना। चढ़ा दीजिए अग्नि देवता के थाली के अंदर। अत्रात्र गच्छति स्वस्ता निवासा भवतो। हाथ जोड़ के प्रणाम करो अग्नि देवता। बढ़िया 2 मिनट हो तो आरती करा। हाँ आ रहा हूँ। भगवान गणपति महाराज की आरती उतारी है। सबसे पहले तो भगवान गणपति महाराज की आरती उतारी। ओम गणेभ्यो गणपतिभिचव नमो नमो व्रातेभ्यो व्रातपतिभिचव नमो नमो गतेभ्यो गतपतिभिचव नमो नमो विरूपेभ्यो विरूपेभ्यो नमो नमः। गण हरे ओम वाम गणानान्त्वा गणपति गो हवामहे, प्रियाणान्त्वा प्रियपति गो हवामहे, निधीनान्त्वा निधिपति गो हवामहे। वसो मम आहमयाय गर्भधम त्वमयासि गर्भधम। माता षोडश मातृका देवी की आरती उतारी है। अम्बे अंबिके बालिके नमः। वहाँ पे नौ ग्रह देवता विराजमान, उनका आरती उतारी है। ओम जपाकं काश्यम काश्यपेयम महादुतिम तमो सर्पापंगम प्रणतोस्म दिवाकरम। सर्प देवता की आरती उतारी है। हरि ओम ओम नमो सर्पेभ्यो जय केश पृथ्वी मनोज अंतरिक्षे जय देवतेभ्यः सर्पेभ्यो नमः। सामने भगवान सिद्धार्थनाथ महाराज की आरती उतारी है। मृत्युंजय रुद्राय नीलकंठाय शंभवे अमृतेशाय सर्वाय महादेवाय ते नमः। माता शिप्रा की आरती उतारी है। शिप्रा सर्वत्र पुण्याय ब्रह्म हत्याहरणे वंतिकाय विशेषेण शिप्रा उत्तर वाहिनी। समस्त देवी देवता की आरती उतारी है। अपने मंडल पूर्व समस्त देवी देवता विराजमान, इनकी आरती उतारी है। कपूर गौरम करुणावतारम संसारसारम भुजगेन्द्रहारम सदा वसंतम अरविंदे भवम भवानी श्वेतम नमामि। मंगलम भगवान विष्णु मंगलम गरुड़ध्वज मंगलम पुण्डरीकाक्ष मंगलाय तनोहरि सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। शीतलीकरणम आशुतोष धरणम देवीं दद्यात। आप हाथ गीले करके आरती दे दीजिएगा भगवान को, स्वयं आरती ले लीजिएगा। सकल यजमान गणों की तरफ से 3 बार पुनः आरती लीजिएगा। सकल यजमान गणों की तरफ से आत्म कल्याणाते, यजमान कल्याणाते, यजमान परिवार कल्याणाते स्वयं ग्रहित्वा। पुनः पुष्प अक्षत ले लीजिएगा। पुष्प अक्षत जो दिख जाए अपने हाथ में रख लीजिएगा थोड़े से। ओम एकदंता विद्महे वक्रतुंडाय धीमहि तन्नो दंत प्रचोदयात्। ओम कात्यायनी च विद्महे कन्याकुमारिकाय धीमहि तन्नो देवी प्रचोदयात्। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ओम विष्णुषाय विद्महे ज्योतिर्पालाय धीमहि तन्नो भैरव प्रचोदयात्। एक तंत्र एक मंत्र मंत्र पुष्पांजलि समर्पयामि। चढ़ा दीजिएगा। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतं सुखं पत्ये पुण्योऽहं धन्योऽहं तव दर्शनं मंत्रहीनं क्रियाहीनं भक्तिहीनं तुरेश्व यत्पूजनं मया देव परिपूर्णं तदास्तु मे। हाथ जोड़ के प्रणाम कीजिए, हाथ जोड़े प्रणाम कीजिए। प्रार्थना पूर्वक नमस्कार। बोले हे भगवान सर्प देवता, बोले इस जन्म के पूर्व जन्म के बोलो काया से वाचा से बोले मन से बुद्धि से बोले जाने में अनजाने में बोलो मेरे सकल यजमान द्वारा बोले यजमान के परिवार के द्वारा बोले किसी भी सदस्य के द्वारा आपको हानि पहुँचाने में ही हो, क्षति पहुँचाने में ही हो, तो बोले हे सर्प देवता बोला आज अवंतिका नगरी में सिद्धवट घाट पे शिप्रा नदी के किनारे तट पर आपका अभिषेक पूजन करा है। बोले हे सर्प देवता बोलो समस्त यजमानों को बोलो दोष मुक्त करना, बोलो उनके कष्टों का निवारण करना। बोले हे भगवान आपकी शांति के लिए सर्प पूजन करा है। बोलो समस्त यजमानों को बोलो समस्त यजमानों को दोष मुक्त करना और आपका आशीर्वाद प्रदान करना। हाथ जोड़ के प्रणाम करो। नमो सर्पेभ्यो जय के च पृथिवी मनोजय अंतरिक्षे जय द्वितेभ्यः सर्पेभ्यो नमः। हाथ जोड़ के प्रणाम कर लीजिएगा। प्रार्थना प्रकह नमस्करोमि ही। हो गया नहीं कहा थे? चलो करें चले। रुक जा एक मिनट बैठो। चम्मच में जल भरी। काल सर्पदोष के निमित्त यह समस्त यजमानों की तरफ से बोले अन्नदान, वस्त्रदान, पात्रदान, आचार दक्षिणा, बोले ब्राह्मण भोजन, वस्त्रदान, पात्रदान, आचार दक्षिणा, ब्राह्मण भोजन, जो बनेगा गुरु महाराज को दक्षिणा के रूप में अर्पण करेंगे। इसका पुण्य फल मेरे सकल यजमानों को समय समय पे प्राप्त हो। छोड़ो जमीन पे यथाशक्ति दास है। पुनः जल लीजिएगा। समस्त यजमान गण काल सर्प दोष की शांति के निमित्त है किसी भी शिव मंदिर में एक सोमवार वाले दिन जाके घी का दीपक लगाएं, कच्चा दूध चढ़ाएं और भगवान से कामना कीजिए कि हमारा समस्त रोग और समस्त दोष, समस्त बाधाओं का निवारण हो। ऐसा आशीर्वाद हमें प्रदान कर। छोड़े जल यथाशक्ति दास है। पुनः जल लीजिए। काल सर्प दोष के निवारण के निमित्त पंचमी वाले दिन, जो अगली पंचमी आएगी उस दिन गौ माता को चारा वारा ग्रास वास कुछ भी आप डाल दीजिएगा। छोड़े जल यथाशक्ति दास है। पुनः अक्षर लीजिए, अपने हाथ में पानी लीजिएगा, अक्षर लीजिए अपने हाथ में, सीधे हाथ में जल को रख दीजिएगा नीचे, जल को नीचे रख दीजिएगा। पुनः अक्षर लीजिए अपने हाथ में, बोले हे समस्त देवी देवता, बोले हे गणपति महाराज, सर्वप्रथम पूजन हमने आपका करा। बोले समस्त यजमानों के घर पे, बोले परिवार पे, बोले घर में, कुटुंब में माता रिद्धि सिद्धि के साथ, माता अन्नपूर्णा की माता के साथ विराजमान रहना और समस्त देवी देवता जिस लोक में अपने धाम को पुनः विद्यमान होना। पुनः आपका ध्यान आह्वान करेंगे तो पुनः आप वापिस आके विराजमान होना। मंडल के ऊपर भी सेंटर में अक्षर छोड़ दीजिएगा। अत्र तत्र गच्छति सस्थाने वासा भवतु। बस हाथ जोड़े प्रणाम कर लीजिए। प्रार्थना हम प्रकार नमस्करोमि। चलो अब सब सामग्री जितने भी है अपने सर्पों को नदी में, शिप्रा नदी में विसर्जन कीजिए। सब सामग्री उठा लीजिए यहाँ से और जब रुकिए एक मिनट है ना, अपने आंखों के नीचे जल लगा लीजिए। बस चलो। चलो जल भरो अपने हाथ में, पानी भरो अपने हाथ में। यजमानस्य यजमानस्य गोत्रोच्चाराः शाण्डिल्य यजमानस्य गोत्रोच्चाराः भारद्वाजः गोत्रोच्चाराः शर्मोहमः शुभशरोमः अर्णोभः विश्वासः शर्मः यजमानस्य कालप्रदोष निवारण हेतोः वस्त्रदानः मिष्टान्नदानः अर्पणमस्तोः श्रीकृष्णार्पणमस्तोः धर्मराजा फलमस्तोः। चलो पुनः जल लीजिएगा अपने हाथ में। वस्त्र रखिए, मिष्टान्न का पैकेट रखिएगा। मम यजमानस्य शुभः गोत्रोच्चाराः मम यजमानस्य शुभगोत्रोच्चाराः लोहितः गोत्रोच्चाराः मम यजमानस्य शुभश्रोमः इवलिना इवलिना मोहापात्रः श्रमहमः मम यजमानस्य कालसर्पदोष निवारण हेतोः वस्त्रदानः मिष्टान्नदानः श्रीकृष्णार्पणमस्तु धर्मराया फलमस्तु। हर हर महादेव। चलिए पुनः मिठाई का पैकेट लीजिएगा अपने हाथ में। गुरु जी दो जने के होगा है आचार्य महोदय। यजमानस्य शाण्डिल्यः गोत्रोच्चारः जाय चक्रवर्तिः शर्महमः भोगदानः अर्पणमस्तु। मम यजमानस्य शुभः गोत्रोच्चाराः कश्यपः गोत्रोच्चाराः मम यजमानस्य शुभः शर्मः हेजनोबीनः शर्मः कालसर्पदोषनिवारण हेतुः भोगदान अर्पणमस्तु। मम यजमानस्य पुनः गोत्रोच्चाराः कश्यपः गोत्रोच्चारः रजनीशः कुमारः शर्मः मम यजमानस्य कालसर्पदोष निवारण हेतुः भोगदान अर्पणमस्तु। मम यजमानस्य कटियालः मम यजमानस्य कश्यपगोत्रोच्चारः आशुतोषजी कटियालः शर्मः कालसर्पदोष निवारण हेतोः भोगदानः महादान अर्पणमस्तु। मम यजमानस्य शुभः गोत्रोच्चाराः क्षत्रियः गोत्रः कश्यपगोत्रोच्चारः धवल मम यजमानस्य क्षत्रियः गोत्रोच्चारः शुभश्रोमः धवलः राजपूतः शर्मः मम यजमानस्य समस्त कालसर्पदोष निवारण हेतुः भोगदान महादानः श्रीकृष्णार्पणमस्तु धर्मराजार्पणमस्तु। मम यजमानस्य शुभः गोत्रोच्चाराः वस्य गोत्रोच्चाराः कृष्णानन्दरायः शर्मः मम यजमानस्य कालसर्पदोष निवारण हेतुः भोगदानः श्रीकृष्णार्पणमस्तु धर्मराजार्पणमस्तु। हाथ जोड़ लिए, प्रणाम कर लिया, प्रार्थना कृतः नमस्करोमि।